प्रिय मित्राणि नमस्कारः। मणिका इति नवम कक्षायाः अभ्यास पुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अधुना वयं तृतीयस्य अभ्यासस्य द्वितीयं भागं पठामः। अस्मिन् भागे वयं णत्वविधानम् इति विषयं पठामः। अधोलिखितं वाक्यद्वयं सावधानं पठत। देशरक्षा नराणां प्रथमं कर्तव्यम्। वाटिकायां लतानां शोभा दर्शनीया। वाक्यद्वये नराणां इति पदस्य लतानां इति पदस्य च रेखांकनं कृतम् अस्ति। नराणाम् इत्यत्र लतानाम् इत्यत्र च का विभक्तिः किं च वचनम् अस्ति? साधु, अत्र उभयत्र षष्ठी विभक्तिः बहुवचनं च अस्ति। उभयत्र षष्ठी विभक्तिः अस्ति, बहुवचनं च अस्ति। तर्हि उभयोः पदयोः मध्ये कः भेदः? भेदः अस्ति। एकत्र नरा इति अस्ति, अन्यत्र लता इति अस्ति। इतोपि अन्यः कश्चन भेदः अस्ति वा अत्र? सत्यम्, एकत्र णाम् इति अस्ति, अन्यत्र च नाम् इति अस्ति। सामान्यतः षष्ठी विभक्ति बहुवचने नाम इति भवति, यथा लतानाम्, बालानाम्, फलानाम्, लेखनीनाम्। किन्तु कुत्रचित् नगराणाम्, पितॄणाम्, वर्षाणाम्, विषयाणाम् इति णाम् अपि भवति। पश्यन्तु, अत्र एतेषु पदेषु णवर्णः श्रूयमाणः अस्ति, किन्तु णाम् नाम् इति भेदः किमर्थम् अस्ति? अस्तु, पदविश्लेषणं कृत्वा पश्यामः। अत्र केषाञ्चित् पदानां वर्णविच्छेदः कृतः अस्ति। पश्यन्तु, लतानां ल अ त आ न आ म, बालानां ब आ ल आ न आ म, फलानां फ अ ल आ न आ म, लेखनीनाम् ल ए ख अ न ई न आ म। अधुना अधोलिखितेषु ऋ ऋ अथवा ष इति वर्णः कुत्र कुत्र अस्ति इति पश्यामः। नराणां न अ ऋ आ ण आ म, अत्र ऋ मध्ये अस्ति। पितॄणां प इ त ऋ ण आ म, अत्र ऋ मध्ये अस्ति। विषयाणां व इ ष अ य आ ण आ म, अत्र ष मध्ये अस्ति। एकं विषयं मनसि स्थापयत। यदि
पदस्य मध्ये र वर्णः भवति, तस्य अग्रे न वर्णः भवति, तर्हि नकारस्य स्थाने ण वर्णः भवति। यथा न अ र आ न आ म। अत्र पूर्वं रेफः अस्ति, तदनन्तरं नकारः अस्ति, अतः न इत्यस्य स्थाने ण इति भवति। ततः मेलनेन नराणाम् इति भवति। किन्तु लतानाम् इत्यत्र लताणाम् इति न भवति, यतः अत्र नकारात् पूर्वं ऋ, ष अथवा ऋकारः नास्ति, अतः परिवर्तनं नास्ति, लतानाम् इत्येव भवति। एषः विषयः मनसि स्थापनीयः। यदा एकस्मिन् एव पदे ऋवर्णात् परे नकारः भवति, तदा तस्य नकारस्य स्थाने णकारः भवति। अत्र शङ्का, किं मात्रं रवर्णात् एव परस्य नकारस्य णकारः भवति वा? न तथा, इतोपि वर्णत्रयम् अस्ति यस्मात् परस्य नकारस्य णकारः भवति। किं तत् वर्णत्रयम्? रि, रि, श इति एतत् वर्णत्रयम्। एतस्मात् वर्णत्रयात् परस्य अपि नकारस्य णकारः भवति, ऋकारात् परस्य नकारस्य णकारः भवति। अधुना वदन्तु, नृणाम् इति शुद्धं रूपम् अस्ति वा? न, अशुद्धम् अस्ति। किमर्थं नृणाम् इति अशुद्धम् अस्ति? यतोहि अत्र ऋकारात् परे नकारः अस्ति, अतः तस्य णकारः भवति। साधु, तर्हि शुद्धं रूपं किम्? नृणाम् इत्येव शुद्धं रूपम्। षकारात् परस्य नकारस्य णकारः भवति। तर्हि अधुना वदन्तु, विषयानाम् इति अशुद्धम् अस्ति वा? आम्, सत्यम्, अशुद्धम् अस्ति। किमर्थं विषयानाम् इति अशुद्धम् अस्ति? यतोहि अत्र षकारात् परे नकारः अस्ति, अतः तस्य णकारः भवति। साधु, तर्हि शुद्धं रूपं किम्? विषयाणाम् इत्येव शुद्धं रूपम्। अत्र अधोलिखितेषु पदेषु ऋ, ऋ, र, ष इति एषु केन कारणेन न स्थाने ण जातः अस्ति इति कोष्ठके लिखत इति निर्देशः दत्तः अस्ति। पश्यन्तु, अत्र आरम्भे उदाहरणम् अस्ति भ्रातॄणाम् इति। अत्र णकारः किमर्थम् आगतः? अत्र पदस्य मध्ये ऋकारः अस्ति, अतः णकारः आगतः। अतः कोष्ठके ऋ इति लिखितम्। वृषेण इत्यत्र षकारात् परे नकारः अस्ति, अतः तस्य णकारः भवति, अतः कोष्ठके ष इति लिखितम्। अधुना अग्रिमान् कोष्ठकान् अपि पूरयामः। पुरुषेण अत्र षकारः अस्ति, अतः षकारात् परस्य नकारस्य स्थाने णकारः भवति, अतः कोष्ठके ष इति लिखामः। भीषणः, अत्र षकारः अस्ति, अतः
शकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके श इति लिखामः। वर्णनम्। अत्र रकारः अस्ति, अतः रकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके र इति लिखामः। किरणाः। अत्र रकारः अस्ति, अतः रकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके र इति लिखामः। स्वसृणाम्। अत्र ऋकारः अस्ति, अतः ऋकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके ऋ इति लिखामः। आकर्षणम्। अत्र षकारः अस्ति, अतः षकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके श इति लिखामः। श्रवणम्। अत्र रकारः अस्ति, अतः रकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके र इति लिखामः। रामेण। अत्र रकारः अस्ति, अतः रकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके र इति लिखामः। शूर्पणखा। अत्र रकारः अस्ति, अतः रकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके र इति लिखामः। कर्णः। अत्र रकारः अस्ति, अतः रकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके र इति लिखामः। पोषणम्। अत्र षकारः अस्ति, अतः षकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके ष इति लिखामः। परिणामः। अत्र रकारः अस्ति, अतः रकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके र इति लिखामः। वारिणी। अत्र रकारः अस्ति, अतः रकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके र इति लिखामः। अरिणा। अत्र रकारः अस्ति, अतः रकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके र इति लिखामः। कृष्णः। अत्र षकारः अस्ति, अतः षकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके ष इति लिखामः। ऋणम्। अत्र ऋकारः अस्ति, अतः ऋकारात् परस्य नकारस्य स्थाने णकारः भवति। अतः कोष्ठके ऋ इति लिखामः। अस्माभिः ज्ञातं यत् ऋ ऋ र ष इति वर्णानां कारणेन न स्थाने ण भवति, परन्तु इदानीम् अधोलिखितानि पदानि पठत। रामान्। पितॄन्। त्रीन्। वृषान्। हरीन्।
ऋषीन इति एतेषु पदेषु न वर्णात् पूर्वं रु र र श इति एतेषु वर्णेषु कः वर्णः अस्ति रामान इत्यत्र न वर्णात् पूर्वं र वर्णः अस्ति पितृन इत्यत्र न वर्णात् पूर्वं रु वर्णः अस्ति त्रीन इत्यत्र न वर्णात् पूर्वं ऋ वर्णः अस्ति वृषान इत्यत्र न वर्णात् पूर्वं ष वर्णः अस्ति हरीन इत्यत्र न वर्णात् पूर्वं ऋ वर्णः अस्ति ऋषीन इत्यत्र न वर्णात् पूर्वं ष वर्णः अस्ति एतेषु पदेषु सर्वत्र न वर्णात् पूर्वं ऋ ऋ र श एतेषु कश्चन वर्णः अस्ति एव तथापि न वर्णस्य स्थाने ण वर्णः किमर्थं न जातः तर्हि तु एतानि पदानि अशुद्धानि एव खलु न तथा अत्र अस्ति कश्चन नियमः पश्यत रामान पितृन त्रीन वृषान हरीन ऋषीन इति एतेषु पदेषु न वर्णः कुत्र अस्ति वर्ण विश्लेषणं कृत्वा पश्यामः ऋ आ म आ न किं नवर्णः पदस्य आदौ अस्ति वा नैव आदौ नास्ति तर्हि मध्ये अस्ति वा न तु मध्ये अपि नास्ति तर्हि पदस्य अन्ते अस्ति वा आम् सत्यं पदान्ते एव अस्ति एवमेव सर्वेषु पदेषु नवर्णः पदस्य अन्ते एव अस्ति अतः सर्वदा स्मरत यत्र नवर्णः पदस्य अन्ते भवति तत्र नवर्णस्य स्थाने णवर्णः न भवति यथा रामान पितृन त्रीन वृषान हरीन इति एतेषु उदाहरणेषु नवर्णः सर्वत्र पदान्ते अस्ति अतः तस्य स्थाने णवर्णः न भवति अधुना रिक्तस्थानानां पूर्तिं न अथवा ण इति वर्णेन कुरुता यथा परिणामः गायनम् प्रथमं रिक्तस्थानम् अस्ति भाषा अम् इति अत्र रिक्तस्थाने न भवेत् अथवा ण रिक्तस्थाने ण इत्येव वर्णः आगच्छति किमर्थम् अत्र णवर्णः आगच्छति पश्यन्तु सर्वत्र रूपेषु प्रथमतया नकारः एव भवति रूपं दृष्ट्वा निर्णयः कर्तव्यः भवति यत् कुत्र न स्थाने णकारः भवेत् कुत्र च णकारः न भवेत् इति भाषणम् इत्यत्र अपि प्रथमतया भाषणम् इत्येव भवति परन्तु इदम् अशुद्धम् अस्ति भाषणम् इत्यत्र नवर्णात् पूर्वं षवर्णः अस्ति अतः नवर्णस्य स्थाने णवर्णः भवति भाषणम् इति एव शुद्धं रूपं भवति रामचन्द्रे अ इति अत्र रिक्तस्थाने णवर्णः आगच्छति यतः रामचन्द्रेन इति अशुद्धपदे नवर्णात् पूर्वं रवर्णः अस्ति अतः
नवर्णस्य स्थाने णवर्णः भवति। रामचन्द्रे ण अ रामचन्द्रेण इति शुद्धं रूपं भवति। पितृ अत्र तु न इत्येव रिक्तस्थाने पूरयामः। किमर्थं णवर्णः न पूर्यते? पूर्वम् उक्तं किल यत् पदान्तस्य नवर्णस्य स्थाने णवर्णः न भवति। अहो, तर्हि अत्र नवर्णः पदान्ते अस्ति वा? सत्यम्। प इ त ऋ न इत्यत्र नवर्णः पदान्ते अस्ति। कारका इ अत्र रिक्तस्थाने णवर्णः भवेत् खलु? आम्, सत्यम्। कुतः णवर्णः भवेत्? यतोहि कारकानि अत्र नवर्णात् पूर्वं रवर्णः अस्ति, अतः नवर्णस्य स्थाने णवर्णः भवति। कारकाण इ कारकाणि इति शुद्धं रूपं भवति। महाराजा अत्र रिक्तस्थले नवर्णः एव भवतु, यतः महाराजान् इत्यत्र नवर्णः पदान्ते अस्ति, अतः ण न भवति। महाराजान् इत्येव अत्र शुद्धं रूपं, न तु महाराजान् इति। सन्तोषे अ अत्र रिक्तस्थाने न भवेत् अथवा ण ण इत्येव। किमर्थं तथा? यतः अत्र अशुद्धं रूपं सन्तोषेन इति भवति। सन्तोषेन इत्यत्र नवर्णात् पूर्वं षवर्णः अस्ति, अतः नवर्णस्य स्थाने णवर्णः भवति। सन्तोषेण इति शुद्धं रूपं भवति। विश्वसा इयम् अत्र तु न इत्येव रिक्तस्थाने पूरयामः। किमर्थं णवर्णः न पूर्यते? यतः विश्वसा न इयम् इत्यत्र णवर्णात् पूर्वं ऋ ऋ र ष इति एतेषु वर्णेषु यः कोऽपि वर्णः नास्ति, अतः णवर्णस्य स्थाने णवर्णः न भवति। अत एव विश्वसनीयम् इत्येव भवति, न तु विश्वसनीयम् इति। समुद्रे अ अत्र रिक्तस्थाने णवर्णः आगच्छति, यतः समुद्रेन इति अशुद्धपदे नवर्णात् पूर्वं रवर्णः अस्ति, अतः नवर्णस्य स्थाने णवर्णः भवति। समुद्रे ण अ समुद्रेण इति शुद्धं रूपं भवति। गृहा इ अत्र रिक्तस्थाने णवर्णः भवेत् खलु? आम्, सत्यम्। कुतः णवर्णः भवेत्? यतोहि गृहाणि अत्र णवर्णात् पूर्वं ऋवर्णः अस्ति, अतः णवर्णस्य स्थाने णवर्णः भवति। गृहा ण इ गृहाणि इति शुद्धं रूपं भवति। द्रव्या आम् अत्र रिक्तस्थाने न भवेत् अथवा ण ण इत्येव। किमर्थं तथा? यतः अत्र अशुद्धं रूपं द्रव्यानाम् इति भवति। द्रव्यानाम् इत्यत्र नवर्णात् पूर्वं रवर्णः अस्ति, अतः नवर्णस्य स्थाने णवर्णः भवति। द्रव्याणाम् इति शुद्धं रूपं भवति। अधुना यस्मिन् पदे ऋ ऋ र
श इति एते तु सन्ति, परन्तु पदांत कारणात् न स्थाने ण न जातः अस्ति। तस्य पदस्य अग्रे विद्यमाने कोष्ठके इति चिह्नेन अंकयत। यथा देवान्, दातृन्, हरीन् अत्र न वर्णः पदान्ते अस्ति, न वर्णात् पूर्वं र वर्णः अपि अस्ति, परन्तु न वर्णः पदान्ते अस्ति इत्यतः न स्थाने ण न भवति। अतः कोष्ठके इत्येव चिह्नं स्थापयामः। गच्छन् इत्यत्र न वर्णात् पूर्वं रु, रु, र, श इति एतेषु वर्णेषु यः कोऽपि वर्णः नास्ति, अतः न वर्णस्य स्थाने ण वर्णः करणीयः इति चिन्तनम् एव व्यर्थम्। अतः कोष्ठके इति चिह्नं स्थापयामः। रक्षन् अत्र न वर्णः पदान्ते अस्ति, न वर्णात् पूर्वं ष वर्णः अपि अस्ति, परन्तु न वर्णः पदान्ते अस्ति इत्यतः न स्थाने ण न भवति। अतः कोष्ठके इति चिह्नं स्थापयामः। साधून् इत्यत्र न वर्णात् पूर्वं ऋ, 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 ष इति एतेषु वर्णेषु यः कोऽपि वर्णः नास्ति, अतः न वर्णस्य स्थाने ण वर्णः न भवितुम् अर्हति। अतः कोष्ठके इति चिह्नं स्थापयामः। स्पृशन् अत्र न वर्णः पदान्ते अस्ति, न वर्णात् पूर्वं ऋवर्णः अस्ति, परन्तु न वर्णः पदान्ते अस्ति इत्यतः न स्थाने ण न भवति। अतः कोष्ठके इति चिह्नं स्थापयामः। आरोहन् अत्र न वर्णः पदान्ते अस्ति, न वर्णात् पूर्वं रवर्णः अस्ति, परन्तु न वर्णः पदान्ते अस्ति अतः न स्थाने ण न भवति। अतः कोष्ठके इति चिह्नं स्थापयामः। आरूढान् इत्यत्र न वर्णः पदान्ते अस्ति, न वर्णात् पूर्वं ऋवर्णः अस्ति, परन्तु न वर्णः पदान्ते अस्ति इत्यतः न स्थाने ण न भवति। अतः कोष्ठके इति चिह्नं स्थापयामः। पालयन् इत्यत्र न वर्णात् पूर्वं ऋ, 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 ष इति एतेषु वर्णेषु यः कोऽपि वर्णः नास्ति, अतः न वर्णस्य स्थाने ण वर्णः न भवितुम् अर्हति। अतः कोष्ठके इति चिह्नं स्थापयामः। महर्षीन् इत्यत्र न वर्णः पदान्ते अस्ति, न वर्णात् पूर्वं ष वर्णः अस्ति, परन्तु न वर्णः पदान्ते अस्ति इत्यतः न स्थाने ण न भवति। अतः कोष्ठके इति चिह्नं स्थापयामः। वर्धमानः इत्यत्र तु न वर्णः पदान्ते नास्ति, तस्मात् पूर्वं ऋवर्णः अपि अस्ति, अतः न वर्णस्य स्थाने णवर्णः भवेत् खलु। तेन वर्धमानः इत्येव शुद्धं भवेत् किल? न, न तथा। वर्धमानः इति एतादृशेषु शब्देषु अस्ति काचिद् विशिष्टा व्यवस्था, तां व्यवस्थाम् अग्रे पठिष्यामः। एतावता तृतीयस्य अभ्यासस्य द्वितीयः भागः समाप्तः। अग्रिमे भागे अपि एतम् एव विचारं
पठिष्यामः। पुनः मिलामः। धन्यवादः।